श्रीगङ्गाष्टोत्तरशतनामावली ॐ गङ्गायै नमः ॐ महाभद्रायै नमः ॐ महामायायै नमः ॐ वरप्रदायै नमः ॐ नन्दिन्यै नमः ॐ पद्मनीलयायै नमः ॐ मीनाक्षयै नमः ॐ पद्मवक् य नमः ॐ भागीरथ्यय नमः ॐ पद्मभ्रूते नमः ॐ ज्ञानमुद्रायै नमः ॐ रमायै नमः ॐ परायै नमः ॐ कामरूपायै नमः ॐ महाविद्यायै नमः ॐ नमः ॐ महाश्रयायै नमः ॐ मालिन्य नमः ॐ महाभोगायै नमः ॐ महाभुजायै नमः ॐ महाभागायै नमः ॐ महोत्साहाय नमः ॐ दिव्याङ्गायै नमः ॐ सुरवन्दितायै नमः ॐ भगवत्यै नमः ॐ महापाशायै नमः ॐ महाकारायै नमः ॐ महाङ्गकुशायै नमः ॐ वीतायै नमः ॐ विमलायै नमः ॐ विश्वायै नमः ॐ विद्युन्मालायै नमः ॐ वैष्णव्यै नमः ॐ चन्द्रिकाय नमः ॐ चन्द्रवदनाय नमः ॐ चन्द्रलेखाविभूषिताय नमः ॐ शुच्यै नमः ॐ सुरसायै नमः ॐ देवै नमः ॐ दिव्यालङ्कारभूषितायै नमः ॐ शीतलायै नमः ॐ वसुधायै नमः ॐ कोमलाय नमः ॐ महाभद्रायै नमः ॐ महाबलाय नमः ॐ भोगदाय नमः ॐ भारत्यै नमः ॐ भामायै नमः ॐ गोविन्दायै नमः ॐ गोमत्यय नमः ॐ शिवायै नमः ॐ जटिलायै नमः ॐ हिमालयवासाय नमः ॐ कृष्णायै नमः ॐ विष्णुरूपिण्यय नमः ॐ वैष्णवय नमः ॐ विष्णुपादसम्भवाय नमः ॐ विष्णुलोकसाधनायै नमः ॐ सौदामन्यै नमः ॐ सुधामूर्तये नमः ॐ सुभद्राय नमः ॐ सुरपूजितायै नमः ॐ सुवासिन्यै नमः ॐ सुनासाय नमः ॐ विनिद्रायै नमः ॐ मीनलोचनाय नमः ॐ पवित्ररूपिण्यै नमः ॐ विशालाक्षय नमः ॐ शिवजायायै नमः ॐ महाफलायै नमः ॐ त्रयीमूर्तये नमः ॐ त्रिकालज्ञायै नमः ओम ओगुणा नम ओम शास्त्रण्य नम ओम नम ओप्रदा नम ओम, ओम स्वरात्मकाय नम सकल पाप विनाशकाय नम ओम शिवस्य जटास्थिताय नमः ॐ महादेव्यै नमः ॐ मकरवाहिन्यै नमः ॐ धूम्रलोचनमर्दनायै नमः ॐ सर्वदेवस्तुतायै नमः ॐ सौम्यायै नमः ॐ सुरासुरनमस्कृतायै नमः ॐ कारुण्यायै नमः ओ अपराधरा नम ओम रूपसौभाग्यदाय नम ओम रक्षा नम ओम वरारोहाय नम ओम अमृतकलशारिण्य नम ओम वारीजासना नम ओम, ओम चित्रांबराय नम ॐ चित्रगन्धायै नमः ॐ चित्रमाल्यविभूषितायै नमः ॐ कान्तायै नमः ॐ कामप्रदायै नमः ॐ वन्द्यायै नमः ॐ मुनिगणसुपूजितायै नमः ॐ श्वेताननायै नमः ॐ नीलभुजायै नमः ॐ तारायै नमः ॐ अभयप्रदायै नमः ॐ अनुग्रहप्रदायै नमः ॐ निरञ्जनायै नमः ॐ मकरासनायै नमः ॐ नीलजङ्घायै नमः ॐ ब्रह्मविष्णुशिवात्मिकायै नमः इति श्रीगङ्गा अष्टोत्तरशतनामावली समाप्ता